श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। विकर्षन् ऊर्मिजालानि। विकर्षन् ऊर्मिजालानि। बृहन्ति लवणाम्भसः। बृहन्ति लवणाम्भसः। विकर्षन्नूर्मिजालानि। विकर्षन्नूर्मिजालानि। बृहन्ति लवणाम्भसः। बृहन्ति लवणाम्भसः। पुप्लुवे कपिशार्दूलो। पुप्लुवे कपिशार्दूलो। विकिरन्निव रोदसी। विकिरन्निव रोदसी। पुप्लुवे कपिशार्दूलो। पुप्लुवे कपिशार्दूलो। विकिरन्निव रोदसी। विकिरन्निव रोदसी। विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसः। पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी। मेरुमन्दर सङ्काशान्। मेरुमन्दर सङ्काशान्। उद्गतान् स महार्णवे। उद्गतान् स महार्णवे। मेरुमन्दर सङ्काशान्। मेरुमन्दर सङ्काशान्। उद्गतान् स महार्णवे। उद्गतान् स महार्णवे। अत्यक्रामन् महावेगः। अत्यक्रामन् महावेगः। तरङ्गान् गणयन्निव। तरङ्गान् गणयन्निव। अत्यक्रामन् महावेगः। अत्यक्रामन् महावेगः। तरङ्गान् गणयन्निव। तरङ्गान् गणयन्निव। मेरुमन्दर सङ्काशान् उद्गतान् स महार्णवे। अत्यक्रामन् महावेगः। तरङ्गान् गणयन्निव। तस्य वेगसमुद्धूतम्। तस्य वेगसमुद्धूतम्। जलं सजदलं तदा। जलं सजललं तदा। तस्य वेगसमुद्धूतम्। तस्य वेगसमुद्धूतम्। जलं सजलदं तदा। जलं सजलदं तदा। अम्बरस्थं बिभ्राज। अम्बरस्थं बिभ्राज। शारदाभ्रमिवाततम्। शारदाभ्रमिवाततम्। अम्बरस्थं बिभ्राज। अम्बरस्थं बिभ्राज। शारदाभ्रमिवाततम्। शारदाभ्रमिवाततम्। तस्य वेगसमुद्धूतम् जलं सजलदं तदा। अम्बरस्थं बिभ्राज। शारदाभ्रमिवाततम्। तिमिनक्रजशा कूर्मा। तिमिनक्रजशा कूर्मा। दृश्यन्ते विवृतास्तदा। दृश्यन्ते विवृतास्तदा। तिमिनक्रजशा कूर्मा। तिमिनक्रजशा कूर्मा। दृश्यन्ते विवृतास्तदा। दृश्यन्ते विवृतास्तदा। वस्त्रापकर्षणेनैव। वस्त्रापकर्षणेनैव। शरीराणि शरीरिणाम्। शरीराणि शरीरिणाम्। वस्त्रापकर्षणेनैव। वस्त्रापकर्षणेनैव। शरीराणि शरीरिणाम्। शरीराणि शरीरिणाम्। तिमिनक्रजशा कूर्मा दृश्यन्ते विवृतास्तदा। वस्त्रापकर्षणेनैव शरीराणि शरीरिणाम्। प्लवमानं समीक्ष्याथ। प्लवमानं समीक्ष्याथ। भुजङ्गा सागरालयाः। भुजङ्गा सागरालयाः। प्लवमानं समीक्ष्याथ। प्लवमानं समीक्ष्याथ। भुजङ्गा सागरालयाः। भुजङ्गा सागरालयाः। व्योम्नितं कपिशार्दूलम्। व्योम्नितं कपिशार्दूलम्। सुपर्ण इति मेनिरे। सुपर्ण इति मेनिरे। व्योम्नितं कपिशार्दूलम्। व्योम्नितं कपिशार्दूलम्। सुपर्ण इति मेनिरे। सुपर्ण इति मेनिरे। प्लवमानं समीक्ष्याथ भुजङ्गा सागरालयाः। व्योम्नितं कपिशार्दूलम्। सुपर्ण इति मेनिरे। दशयोजनविस्तीर्णा। दशयोजनविस्तीर्णा। त्रिंशद्योजनमायता। त्रिंशद्योजनमायता। दशयोजनविस्तीर्णा। दशयोजनविस्तीर्णा। त्रिंशद्योजनमायता। त्रिंशद्योजनमायता। छाया वानरसिंहस्य। छाया वानरसिंहस्य। जले चारुतराभवत्। जले चारुतराभवत्। छाया वानरसिंहस्य। छाया वानरसिंहस्य। जले चारुतराभवत्। जले चारुतराभवत्। दशयोजनविस्तीर्णा त्रिंशद्योजनमायता छाया वानरसिंहस्य जले चारुतराभवत्। श्वेताभ्रघनराजीव। श्वेताभ्रघनराजीव। वायुपुत्रानुगामिनी। वायुपुत्रानुगामिनी। श्वेताभ्रघनराजीव। श्वेताभ्रघनराजीव। वायुपुत्रानुगामिनी। वायुपुत्रानुगामिनी। तस्य सा शुशुभे छाया। तस्य सा शुशुभे छाया। वितता लवणाम्भसि। वितता लवणाम्भसि। तस्य सा शुशुभे छाया। तस्य सा शुशुभे छाया। वितता लवणाम्भसि। वितता लवणाम्भसि। श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया वितता लवणाम्भसि। शुशुभे स महातेजा। शुशुभे स महातेजा। महाकायो महाकपिः। महाकायो महाकपिः। शुशुभे स महातेजा। शुशुभे स महातेजा। महाकायो महाकपिः। महाकायो महाकपिः। वायुमार्गे निरालम्बे। वायुमार्गे निरालम्बे। पक्षवानिव पर्वतः। पक्षवानिव पर्वतः। वायुमार्गे निरालम्बे। वायुमार्गे निरालम्बे। पक्षवानिव पर्वतः। पक्षवानिव पर्वतः। शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः। येनासौ याति बलवान्। येनासौ याति बलवान्। वेगेन कपिकुञ्जरः। वेगेन कपिकुञ्जरः। येनासौ याति बलवान्। येनासौ याति बलवान्। वेगेन कपिकुञ्जरः। वेगेन कपिकुञ्जरः। तेन मार्गेण सहसा। तेन मार्गेण सहसा। द्रोणीकृत इवार्णवः। द्रोणीकृत इवार्णवः। तेन मार्गेण सहसा। तेन मार्गेण सहसा। द्रोणीकृत इवार्णवः। द्रोणीकृत इवार्णवः। येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः। आपाते पक्षिसङ्घानाम्। आपाते पक्षिसङ्घानाम्। पक्षिराज इवाबभौ। पक्षिराज इवाबभौ। आपाते पक्षिसङ्घानाम्। आपाते पक्षिसङ्घानाम्। पक्षिराज इवाबभौ। पक्षिराज इवाबभौ। हनुमान् मेघजालानि। हनुमान् मेघजालानि। प्रकर्षन् मारुतो यथा। प्रकर्षन् मारुतो यथा। हनुमान् मेघजालानि। हनुमान् मेघजालानि। प्रकर्षन् मारुतो यथा। प्रकर्षन् मारुतो यथा। आपाते पक्षिसङ्घानां पक्षिराज इवाबभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा। प्रविशन्नभ्रजालानि। प्रविशन्नभ्रजालानि। निष्पतंश्च पुनः पुनः। निष्पतंश्च पुनः पुनः। प्रविशन्नभ्रजालानि। प्रविशन्नभ्रजालानि। निष्पतंश्च पुनः पुनः। निष्पतंश्च पुनः पुनः। प्रच्छन्नश्च प्रकाशश्च। प्रच्छन्नश्च प्रकाशश्च। सूर्यश्च चन्द्रमा इव लक्ष्यते चन्द्रमा इव लक्ष्यते प्रच्छन्नश्च प्रकाशश्च प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते चन्द्रमा इव लक्ष्यते प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते पाण्डरारुणवर्णानि पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च नीलमाञ्जिष्टकानि च पाण्डरारुणवर्णानि पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि कपिना कृष्यमाणानि महाभ्राणि चकाशिरे महाभ्राणि चकाशिरे कपिना कृष्यमाणानि कपिना कृष्यमाणानि महाभ्राणि चकाशिरे महाभ्राणि चकाशिरे पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्लवमानं तु तं दृष्ट्वा प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा प्लवगं त्वरितं तदा प्लवमानं तु तं दृष्ट्वा प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा प्लवगं त्वरितं तदा ववृषु पुष्पवर्षाणि ववृषु पुष्पवर्षाणि देवगन्धर्वचारणाः देवगन्धर्वचारणाः ववृषु पुष्पवर्षाणि ववृषु पुष्पवर्षाणि देवगन्धर्वचारणाः देवगन्धर्वचारणाः प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा ववृषु पुष्पवर्षाणि देवगन्धर्वचारणाः ततापनहितं सूर्यः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरम् प्लवन्तं वानरेश्वरम् ततापनहितं सूर्यः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरम् प्लवन्तं वानरेश्वरम् सिषेवे च तदा वायु सिषेवे च तदा वायु रामकार्यार्थसिद्धये रामकार्यार्थसिद्धये सिषेवे च तदा वायु सिषेवे च तदा वायु रामकार्यार्थसिद्धये रामकार्यार्थसिद्धये ततापनहितं सूर्यः प्लवन्तं वानरेश्वरम् सिषेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टुवुश्चैनम् ऋषयस्तुष्टुवुश्चैनम् प्लवमानं विहायसा प्लवमानं विहायसा ऋषयस्तुष्टुवुश्चैनम् ऋषयस्तुष्टुवुश्चैनम् प्लवमानं विहायसा प्लवमानं विहायसा जगुश्च देवगन्धर्वाः जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसम् प्रशंसन्तो महौजसम् जगृश्च देवगन्धर्वाः जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसम् प्रशंसन्तो महौजसम् ऋषयस्तुष्टुवुश्चैनम् प्लवमानं विहायसा जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसम् नागाश्च तुष्टुवुर्यक्षा नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः रक्षांसि विबुधा खगाः नागाश्च तुष्टुवुर्यक्षा नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः रक्षांसि विबुधा खगाः प्रेक्ष्याकाशे कपिवरम् प्रेक्ष्याकाशे कपिवरम् सहसा विगतक्लमम् सहसा विगतक्लमम् प्रेक्ष्याकाशे कपिवरम् प्रेक्ष्याकाशे कपिवरम् सहसा विगतक्लमम् सहसा विगतक्लमम् नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः प्रेक्ष्याकाशे कपिवरम् सहसा विगतक्लमम्। तस्मिन् प्लवगशार्दूले। तस्मिन् प्लवगशार्दूले। प्लवमाने हनुमति। प्लवमाने हनुमति। तस्मिन् प्लवगशार्दूले। तस्मिन् प्लवगशार्दूले। प्लवमाने हनुमति। प्लवमाने हनुमति। इक्ष्वाकुकुलमानार्थी। इक्ष्वाकुकुलमानार्थी। चिन्तयामास सागरः। चिन्तयामास सागरः। इक्ष्वाकुकुलमानार्थी। इक्ष्वाकुकुलमानार्थी। चिन्तयामास सागरः। चिन्तयामास सागरः। तस्मिन् प्लवगशार्दूले प्लवमाने हनुमति। इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः। साहाय्यं वानरेन्द्रस्य। साहाय्यं वानरेन्द्रस्य। यदि नाहं हनुमतः। यदि नाहं हनुमतः। साहाय्यं वानरेन्द्रस्य। साहाय्यं वानरेन्द्रस्य। यदि नाहं हनुमतः। यदि नाहं हनुमतः। करिष्यामि भविष्यामि। करिष्यामि भविष्यामि। सर्ववाच्यो विवक्षताम्। सर्ववाच्यो विवक्षताम्। करिष्यामि भविष्यामि। करिष्यामि भविष्यामि। सर्ववाच्यो विवक्षताम्। सर्ववाच्यो विवक्षताम्। साहाय्यं वानरेन्द्रस्य यदि नाहं हनुमतः। करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम्। अहमिक्ष्वाकुनाथेन। अहमिक्ष्वाकुनाथेन। सगरेण विवर्धितः। सगरेण विवर्धितः। अहमिक्ष्वाकुनाथेन। अहमिक्ष्वाकुनाथेन। सगरेण विवर्धितः। सगरेण विवर्धितः। इक्ष्वाकुसचिवश्चायम्। इक्ष्वाकुसचिवश्चायम्। नावसीदितुमर्हति। नावसीदितुमर्हति। इक्ष्वाकुसचिवश्चायम्। इक्ष्वाकुसचिवश्चायम्। नावसीदितुमर्हति। नावसीदितुमर्हति। अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः। इक्ष्वाकुसचिवश्चायम् नावसीदितुमर्हति। तथा मया विधातव्यम्। तथा मया विधातव्यम्। विश्रमेत यथा कपिः। विश्रमेत यथा कपिः। तथा मया विधातव्यम्। तथा मया विधातव्यम्। विश्रमेत यथा कपिः। विश्रमेत यथा कपिः। शेषं च मयि विश्रान्तः। शेषं च मयि विश्रान्तः। सुखेनातिपतिष्यति। सुखेनातिपतिष्यति। शेषं च मयि विश्रान्तः। शेषं च मयि विश्रान्तः। सुखेनातिपतिष्यति। सुखेनातिपतिष्यति। तथा मया विधातव्यम् विश्रमेत यथा कपिः। शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति। इति कृत्वा मतिं साध्वीम्। इति कृत्वा मतिं साध्वीम्। समुद्रश्छन्नमम्भसि। समुद्रश्छन्नमम्भसि। इति कृत्वा मतिं साध्वीम्। इति कृत्वा मतिं साध्वीम्। समुद्रश्छन्नमम्भसि। समुद्रश्छन्नमम्भसि। हिरण्यनाभं मैनाकम्। हिरण्यनाभं मैनाकम्। उवाच गिरिसत्तमम्। उवाच गिरिसत्तमम्। हिरण्यनाभं मैनाकम्। हिरण्यनाभं मैनाकम्। उवाच गिरिसत्तमम्। उवाच गिरिसत्तमम्। इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमम्भसि। हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमम्। त्वमिहासुरसङ्घानाम्। त्वमिहासुरसङ्घानाम्। पातालतलवासिनाम्। पातालतलवासिनाम्। त्वमिहासुरसङ्घानाम्। त्वमिहासुरसङ्घानाम्। पातालतलवासिनाम्। पातालतलवासिनाम्। देवराज्ञा गिरिश्रेष्ठ। देवराज्ञा गिरिश्रेष्ठ। परिघः सन्निवेशितः। परिघः सन्निवेशितः। देवराज्ञा गिरिश्रेष्ठ। देवराज्ञा गिरिश्रेष्ठ। गिरिश्रेष्ठ। परिघः सन्निवेशितः। परिघः सन्निवेशितः। त्वमिहासुरसङ्गानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठ परिघः सन्निवेशितः। त्वमेषां जातवीर्याणां। त्वमेषां जातवीर्याणां। पुनरेवोत्पतिष्यताम्। पुनरेवोत्पतिष्यताम्। त्वमेषां जातवीर्याणां। त्वमेषां जातवीर्याणां। पुनरेवोत्पतिष्यताम्। पुनरेवोत्पतिष्यताम्। पातालस्याप्रमेयस्य। पातालस्याप्रमेयस्य। द्वारमावृत्य तिष्ठसि। द्वारमावृत्य तिष्ठसि। पातालस्याप्रमेयस्य। पातालस्याप्रमेयस्य। द्वारमावृत्य तिष्ठसि। द्वारमावृत्य तिष्ठसि। त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यताम्। पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि। तिर्यगूर्ध्वमधश्चैव। तिर्यगूर्ध्वमधश्चैव। शक्तिस्ते शैलवर्धितुम्। शक्तिस्ते शैलवर्धितुम्। तिर्यगूर्ध्वमधश्चैव। तिर्यगूर्ध्वमधश्चैव। शक्तिस्ते शैलवर्धितुम्। शक्तिस्ते शैलवर्धितुम्। तस्मात् सञ्चोदयामि त्वाम्। तस्मात् सञ्चोदयामि त्वाम्। उत्तिष्ठ नगसत्तम। उत्तिष्ठ नगसत्तम। तस्मात् सञ्चोदयामि त्वाम्। तस्मात् सञ्चोदयामि त्वाम्। उत्तिष्ठ नगसत्तम। उत्तिष्ठ नगसत्तम। तस्मात् सञ्चोदयामि त्वाम्। तस्मात् सञ्चोदयामि त्वाम्। उत्तिष्ठ नगसत्तम। उत्तिष्ठ नगसत्तम। तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम्। तस्मात् सञ्चोदयामि त्वाम्। उत्तिष्ठ नगसत्तम। स एष कपिशार्दूलः। स एष कपिशार्दूलः। त्वामुपैष्यति वीर्यवान्। त्वामुपैष्यति वीर्यवान्। स एष कपिशार्दूलः। स एष कपिशार्दूलः। त्वामुपैष्यति वीर्यवान्। त्वामुपैष्यति वीर्यवान्। हनुमान् रामकार्यार्थम्। हनुमान् रामकार्यार्थम्। भीमकर्म खमाप्लुतः। भीमकर्म खमाप्लुतः। हनुमान् रामकार्यार्थम्। हनुमान् रामकार्यार्थम्। भीमकर्म खमाप्लुतः। भीमकर्म खमाप्लुतः। स एष कपिशार्दूलः त्वामुपैष्यति वीर्यवान्। हनुमान् रामकार्यार्थम् भीमकर्म खमाप्लुतः। अस्य साख्यं मया कार्यम्। अस्य साख्यं मया कार्यम्। इक्ष्वाकुहितवर्तिनः। इक्ष्वाकुहितवर्तिनः। अस्य साख्यं मया कार्यम्। अस्य साख्यं मया कार्यम्। इक्ष्वाकुहितवर्तिनः। इक्ष्वाकुहितवर्तिनः। मम इक्ष्वाकवः पूज्याः। मम इक्ष्वाकवः पूज्याः। परं पूज्यतमास्तव। परं पूज्यतमास्तव। मम इक्ष्वाकवः पूज्याः। मम इक्ष्वाकवः पूज्याः। परं पूज्यतमास्तव। परं पूज्यतमास्तव। अस्य साख्यं मया कार्यम्। इक्ष्वाकुहितवर्तिनः। मम इक्ष्वाकवः पूज्याः। परं पूज्यतमास्तव। कुरु साचिव्यमस्माकम्। कुरु साचिव्यमस्माकम्। नन कार्यमतिक्रमेत्। नन कार्यमतिक्रमेत्। कुरु साचिव्यस्माकम्। कुरु साचिव्यमस्माकम्। नन कार्यमतिक्रमेत्। नन कार्यमतिक्रमेत्। कर्तव्यम् अकृतं कार्यम्। कर्तव्यम् अकृतं कार्यम्। सता मन्युमुदीरयेत्। सता मन्युमुदीरयेत्। कर्तव्यम् अकृतं कार्यम्। कर्तव्यम् अकृतं कार्यम्। सता मन्युमुदीरयेत्। सता मन्युमुदीरयेत्। कुरु साचिव्यमस्माकम्। नन कार्यमतिक्रमेत्। कर्तव्यम् अकृतं कार्यम्। सदा मन्युमुदीरयेत्। सलिलादूर्ध्वमुत्तिष्ठ। सलिलादूर्ध्वमुत्तिष्ठ। तिष्ठत्वेष कपिस्त्वयि। तिष्ठत्वेष कपिस्त्वयि। सलिलादूर्ध्वमुत्तिष्ठ। सलिलादूर्ध्वमुत्तिष्ठ। तिष्ठत्वेष कपिस्त्वयि। तिष्ठत्वेष कपिस्त्वयि। अस्माकम् अतिथिश्चैव। अस्माकम् अतिथिश्चैव। पूज्यश्च प्लवताम्बरः। पूज्यश्च प्लवताम्बरः। अस्माकम् अतिथिश्चैव। अस्माकम् अतिथिश्चैव। पूज्यश्च प्लवताम्बरः। पूज्यश्च प्लवताम्बरः। सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि। अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः। चामीकरमहानाभ। चामीकरमहानाभ। देवगन्धर्वसेवित। देवगन्धर्वसेवित। चामीकरमहानाभ। चामीकरमहानाभ। देवगन्धर्वसेवित। देवगन्धर्वसेवित। हनूमांस्त्वयि विश्रान्तः। हनूमांस्त्वयि विश्रान्तः। ततः शेषं गमिष्यति। ततः शेषं गमिष्यति। हनूमांस्त्वयि विश्रान्तः। हनूमांस्त्वयि विश्रान्तः। ततः शेषं गमिष्यति। ततः शेषं गमिष्यति। चामीकरमहानाभ देवगन्धर्वसेवित। हनूमांस्त्वयि विश्रान्तः ततः शेषं गमिष्यति। काकुत्स्थस्यानृशंस्यं च। काकुत्स्थस्यानृशंस्यं च। मैथिल्याश्च विवासनम्। मैथिल्याश्च विवासनम्। काकुत्स्थस्यानृशंस्यं च। काकुत्स्थस्यानृशंस्यं च। मैथिल्याश्च विवासनम्। मैथिल्याश्च विवासनम्। काकुत्स्थस्यानृशंस्यं च। काकुत्स्थस्यानृशंस्यं च। मैथिल्याश्च विवासनम्। मैथिल्याश्च विवासनम्। श्रमं च प्लवगेन्द्रस्य। श्रमं च प्लवगेन्द्रस्य। समीक्ष्योत्थातुमर्हसि। समीक्ष्योत्थातुमर्हसि। श्रमं च प्लवगेन्द्रस्य। श्रमं च प्लवगेन्द्रस्य। शमीत्योत्थातुमर्हसि। समीक्ष्योत्थातुमर्हसि। काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनम्। श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि।